जदे परिवंजदे स्थायूनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः सर्गाभिभ्यो जगागुं सिद्धोमुष्णदां पदये नमो नमो सिमद्भ्यो नक्तं जरभ्य प्रग्रन्थानां पदये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पदये नमो नमः ईशुमद्भ्यो तन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छभ्यो विदृद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो चाशुरधाय च नमः सूराय चावधन्ददे च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे सप्रभृताय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णीषवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च हर हर महादेव हर हर महादेव संच मे मयश्च मे प्रियंच मे न कामश्च मे सौमनसश्च मे भद्रमच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रवणं च मे इन्दाज मे दत्ताज मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे सीरं च मे लयश्च मे मृतं च मे क्षं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः अग्निर्नपादवृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविराधं जुहोदन यस्य भान्तिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा स वृत्तिकाविरविसंवदानः अग्निर्नो देवस्तु विदे दधातु नमः पार्वतीपतये हर हर महादेव हर हर महादेव हर हर महादेव पूर्णं दधाति मधुव्योधानेति एकधा ब्राह्मणवहारति एकदेव यजमानायुस्तेजो दधाति नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमः